इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ब्रूनेई देशस्य सफलं भ्रमणं समाप्य राष्ट्रद्वयस्य यात्रायाः द्वितीये चरणे अद्य अपराह्ने सिंगापुर देशस्य लॉयन सिटी नगरं सम्प्राप्तवान्। कर्मचारी निवृत्ति वेतन योजनायाः निवृत्ति वेतनोपभोक्तारः अधुना जनवरी मासस्य 1 दिनाङ्कात् देशस्य कस्यापि बैंकतः स्वस्य निवृत्ति वेतनं प्राप्तुं शक्नुवन्ति। पेरिस पैरालिम्पिक्स क्रीडायां भारतस्य शॉटपुट क्षेपकः सचिन सर्जेरावः खिलाड़ी पुरुषाणां F-40 शॉटपुट क्रीडायाः निर्णायक द्वन्द्वे रजतपदकं समर्जितवान्। अपि च ऋतुविभागेन आगामिषु 7 दिनेषु कोंकण गोवा गुजरात उत्तर पूर्व राजस्थानेषु च अत्यधिकवृष्टेः पूर्वानुमानं प्रकटितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी ब्रूनेई देशस्य सफलं भ्रमणं समाप्य राष्ट्रद्वयस्य यात्रायाः द्वितीये चरणे अद्य अपराह्ने सिंगापुर देशस्य लॉयन सिटी नगरं सम्प्राप्तवान्। सिंगापुर देशस्य गृहकार्यविधिमन्त्रिणा के षण्मुगम इत्यनेन तस्य स्वागतं कृतम्। श्रीमोदी स्वसमकक्षस्य लॉरेंस वोंग इत्यस्य आमन्त्रणेन सिंगापुरस्य भ्रमणं कुर्वन्नस्ति। भ्रमणकाले उभावपि नेतारौ भारत सिंगापुर सामरिक सहभागित्वस्य प्रगतिं समीक्षितुं परस्परहितानां क्षेत्रीय वैश्विक विषयेषु च विचाराणां विनिमयं करिष्यतः। अद्य पूर्वम् उपग्रह प्रक्षेपण यानानां कृते टेलीमेट्री ट्रैकिंग टेलीकमांड केन्द्रस्य सञ्चालनेन परस्पर सहयोगाय भारत ब्रूनेई देशौ MOU इति एतस्मिन् सन्धिपत्रे हस्ताक्षरं कृतवन्तौ। उभयदेशौ परस्परहितानां सर्वेषु क्षेत्रेषु सम्बन्धं सुदृढं प्रगाढं च कर्तुं द्वैपाक्षिक सम्बन्धान् अपि वर्धितुं निर्णयम् अकुरुताम्। बन्दरसेरी बेगावन इत्यत्र प्रधानमन्त्री नरेन्द्र मोदी इत्यस्य ब्रूनेई देशस्य सुल्तान हाजी हसनल बोल्किया इत्यस्य च मध्ये प्रतिनिधिस्तरीय वार्तायाः अनन्तरम् अयं निर्णयः कृतः अस्ति। वार्तालापस्य समये स्वस्य भाषणे प्रधानमन्त्री अवदत् यत् भारतस्य एक्ट ईस्ट पॉलिसी इत्यस्य इण्डो पैसिफिक दृष्टिकोणस्य च महत्वपूर्ण सहभागिरूपेण ब्रूनेई देशः उभयोः राष्ट्रयोः उज्ज्वल भविष्यस्य प्रत्याभूतिः अस्ति। कर्मचारी निवृत्ति वेतन योजनायाः निवृत्ति वेतनोपभोक्तारः अधुना जनवरी मासस्य 1 दिनाङ्कात् देशस्य कस्यापि बैंकतः स्वस्य निवृत्ति वेतनं प्राप्तुं शक्नुवन्ति। अनेन कर्मचारी भविष्य निधि संगठनस्य 78 लक्षतः अधिकाः निवृत्ति वेतनोपभोक्तारः उपकृताः भविष्यन्ति। केन्द्रीय श्रम रोजगार मंत्री डॉक्टर मनसुख मांडविया अवदत् यत् केन्द्रीकृत निवृत्ति वेतन देय व्यवस्थायाः अनुमोदनं EPFO इत्यस्य आधुनिकीकरणे महत्वपूर्णं सोपानमस्ति इति। सः अवदत् यत् देशस्य कस्यापि बैंक शाखायाः निवृत्ति वेतन वितरणेन निवृत्ति वेतनोपभोक्तॄणां दीर्घकालस्य समस्याः समाप्ताः भविष्यन्ति इति। राष्ट्रपतिः द्रौपदी मुर्मू वर्या महाराष्ट्रस्य लातूर जनपदस्य उदगीर नगरे विश्व शान्ति बुद्ध विहारस्य उद्घाटनं राष्ट्राय समर्पणं च कृतवती। राष्ट्रपतिः विहारस्य अन्तः गौतम बुद्धस्य प्रतिमाम् अपि प्रतिष्ठापितवती। सहैव डॉक्टर बाबा साहेब अम्बेडकर वर्यस्य प्रतिमायाः उपरि पुष्पमालां समर्पयित्वा श्रद्धाञ्जलिं प्रायच्छत्। अस्मिन् कार्यक्रमे पारम्परिक बुद्ध पूजा समारोहः आसीत्। उदगीर नगरे उद्घाटितः नूतनः बुद्ध विहारः कर्णाटकस्य कलबुर्गी नगरे बुद्ध विहारस्य प्रतिरूपमस्ति। एषः 15 हेक्टेयर परिमिते क्षेत्रे स्थितः अस्ति, यत्र 1200 अनुयायिनः निवासयोग्यं ध्यानकेन्द्रम् अस्ति। यूक्रेन देशे मन्त्रिमण्डलस्य सदस्यैः सह न्यूनातिन्यूनं 6 अधिकारिणः प्रत्याशिताः। प्रमुख सर्वकारीय प्रत्यावर्तन चरणात् प्राक् निज पदेभ्यः त्यागपत्रं प्रदत्तवन्तः।
ये त्यागपत्रं दत्तवन्तः तेषु उपप्रधानमन्त्री यूक्रेन देशस्य राज्य सम्पत्ति कोषस्य प्रमुखाः च सम्मिलिताः सन्ति। राष्ट्रपतेः वरिष्ठतमेषु सहायकेषु अन्यतमः रोस्टॉलाव सुरमा अपि राष्ट्रपतेः आदेशानुसारं निष्कासितः। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। श्री गुरु ग्रन्थ साहबस्य प्रकाश पर्वे प्रधानमन्त्री नरेन्द्र मोदी देशवासिभ्यः शुभकामनाः प्रदत्तवान्। एकस्मिन् सामाजिक सञ्जालपटलीय सन्देशे श्री मोदी अवदत् यत् श्री गुरु ग्रन्थ साहबः सम्पूर्णे विश्वे कोटिशः जनान् प्रेरयति, जनान् अन्येषां सेवायै परिचर्यायै च प्रेरयति। सः अवदत् समाजे भ्रातृत्वस्य सौहार्दस्य च भावं प्रवर्तयितुम् अपि जनान् प्रेरयति। श्री गुरु ग्रन्थ साहबस्य ज्ञानेन समाजे सामञ्जस्य स्थापयितुं जनानां मार्गदर्शनं भविष्यति इति प्रधानमन्त्रिणा आशा प्रकटिता। केन्द्रेण नागालैण्डस्य राष्ट्रिय समाजवादी परिषदः के निकी इत्यनेन सह युद्धविरामसन्धिम् एकवर्षं यावत् विस्तारितः। गृहमन्त्रालयेन उक्तं यत् राज्ये स्थायि शान्तिं प्रवर्तयितुं केन्द्रेण नागालैण्डस्य राष्ट्रिय समाजवादी परिषद के निकी च परस्परं निर्णयं कृतवन्तौ यत् 24-2000तमवर्षस्य सितम्बर मासस्य 8 दिनाङ्कात् प्रभावी युद्धविरामसन्धिः एकवर्षं यावत् विस्तारः करणीयः। भारत ऋतुविभागेन अनुमानितं यत् अद्य गुजराते प्रचण्डवृष्टिः भविष्यति। ऋतुविभागेन आगामिषु 7 दिनेषु कोंकण, गोवा, गुजरात, असम, मेघालय, नागालैंड, मणिपुर, मिजोरम, त्रिपुरा, उत्तर पूर्व राजस्थानेषु च अत्यधिकवृष्टेः पूर्वानुमानं प्रकटितम्। विभागेन सप्ताहे पश्चिम मध्य पूर्वोत्तर भारते, तटीय कर्नाटके, केरले, माहे, लक्षद्वीपे, अंडमान निकोबार द्वीप समूहे, उपहिमालयीय पश्चिमबंगे, सिक्किमे च व्यापकरूपेण लघुतः मध्यमवृष्टेः संभावनापि प्रकटितास्ति। अद्य कैमरून देशे मार्गदुर्घटनायां न्यूनातिन्यूनम् 8 जनाः मृताः, 50तः अधिकाः जनाः च व्रणिताः अभवन्। केचन पीडिताः अवकाशात् प्रत्यागताः छात्राः आसन्। स्थायि आरक्षकाणां मतेन अस्य प्रदेशस्य डश्चांग नगरे द्रुतगत्या गमनं कुर्वताम् अनियन्त्रित बस यानस्य कारणात् दुर्घटना अभवत्। दुर्घटनायाः कारणम् अद्यापि अन्विष्यते। लद्दाखस्य कुर्बाथांग नगरे रोग अन्वेषण कार्यालय सम्मेलन सभागारे 3 दिवसीय क्षमता निर्माण कार्यशालायाः उद्घाटनम् अभवत्। लद्दाख कौशल विकास मिशन इत्यस्य अन्तर्गतं मण्डल कौशल समित्या अयम् उपक्रमः पशुपालन विभागेन सह सहयोगेन सम्पूर्णे कारगिल मण्डले दुग्ध उत्पादनस्य, पशुधन प्रवर्धनस्य च उन्नतेः कृते स्थानीय दुग्ध कृषकाणाम् आधुनिक पद्धतीनां सशक्तीकरणार्थं च परिकल्पितः अस्ति। अस्मिन् कार्यक्रमे आधुनिक दुग्ध प्रबन्धन तन्त्राणि, रोग निवारण नियन्त्रणं, दक्ष दुग्ध उत्पादनं, पशुधन स्वास्थ्यं, उत्पादकतायाः च उन्नतेः रणनीतिः चेत्यादयः महत्वपूर्णाः विषयाः व्यापकरूपेण अन्तर्भवन्ति। पेरिस पैरालम्पिक्स क्रीडायां भारतस्य शॉटपुट क्षेपकः सचिन सर्जेरावः खिलाड़ी पुरुषाणां F-40 शॉटपुट क्रीडायाः निर्णायकद्वन्द्वे 16.32 मीटर परिमितं यावत् वॉलोपिंग इति क्षेपणं कृत्वा रजतपदकं समर्जितवान्। तत्रैव भारतीय पैरा बैडमिण्टन दलम् अद्य 24-2000तमवर्षस्य पेरिस पैरालम्पिक क्रीडायाः गौरवपदकैः सह भारतं प्रत्यागतम्। दलेन उत्कृष्टतायाः यथार्थभावनायाः च प्रदर्शनं कृतम्। इति वार्ताः।